हरिओम। नमस्कार मित्रों, स्वागत है आपका। आज हम मनुस्मृति के सप्तम अध्याय का मूल वाचन करेंगे, जो परीक्षा की दृष्टि से पिछले 2 अध्यायों से भी बहुत महत्वपूर्ण है। वर्तमान में इसके श्लोक पूछे जा रहे हैं जिनमें हमें संशय हो जाता है कि ये श्लोक याज्ञवल्क्य स्मृति का है या मनुस्मृति के 7वें अध्याय का है या अर्थशास्त्र का है। तो इसीलिए इस सप्तम अध्याय के वाचन को आप निरंतर अधिक से अधिक श्रवण करें। तो चलिए प्रारंभ करते हैं। अथ मनुस्मृति सप्तमोऽध्यायः। राजधर्मान् प्रवक्ष्यामि यथा वृत्तो भवेन्नृपः। शम्भवश्च यथा तस्य सिद्धिश्च परमा यथा। ब्राह्मं प्राप्तेन संस्कारं क्षत्रियेण यथा विधि। सर्वस्यास्य यथा न्यायं कर्तव्यं परिरक्षणम्। अराजके हि लोकेऽस्मिन् सर्वतो विद्रुते भयात्। रक्षामरथस्य सर्वस्य राजानम् असृजत् प्रभुः। इन्द्रानिलयमार्काणाम् अग्नेश्च वरुणस्य च चन्द्रवित्तेशयोश्चैव मात्रा निःसृत्य शाश्वतीः। यस्माद् येषां सुरेन्द्राणां मात्राभ्यो निर्मितो नृपः। तस्माद् अभिभवत्येष सर्वभूतानि तेजसा। तपत्यादित्यवच्चैष चक्षुंषि च मनांसि च। न चैवं भुवि शक्नोति कश्चिदप्यभिवीक्षितुम्। सोऽग्निर्भवति वायुश्च शूर्कः सोमः स धर्मराट्। स कुबेरः स वरुणः स महेन्द्रः प्रभावतः। बालोऽपि नावमन्तव्यो मनुष्य इति भूमिपः। महती देवता ह्येषा नररूपेण तिष्ठति। एकमेव दहत्यग्निर्नरं दुरूपशार्पिणं। कुलं दहति राजाग्निः शपशुद्रव्यसञ्चयम्। कार्यं सोऽवेक्ष शक्तिं च देशकालौ च तत्त्वतः। कुरुते धर्मासिद्ध्यर्थं विश्वरूपं पुनः पुनः। यस्य प्रसादे पद्माश्रीर्विजयश्च पराक्रमे। मृत्युश्च वसति क्रोधे सर्वतेजमयो हि सः। तं यस्तु द्वेष्टि सम्मोहात् स विनश्यत्यसंशयम्। तस्य ह्याशु विनाशाय राजा प्रकुरुते मनः। तस्माद्धर्मं यमिष्टेषु सविवस्येन्नराधिपः। अनिष्टं चाम्यनिष्टेषु तं धर्मं न विचालयेत्। तस्यार्थै सर्वभूतानां गोप्तारं धर्ममात्मजं। ब्रह्मतेजोमयं दण्डम् असृजत् पूर्वमीश्वरः। तस्य सर्वाणि भूतानि स्थावराणि चराणि च भयाद्भोगाय कल्पन्ते स्वधर्मान्न चलन्ति च। तं देशकालौ शक्तिं च विद्यां चावेक्ष्य तत्त्वतः। यथार्हतः सम्प्रणयेन् नरेष्वन्यायवर्तिषु। स राजा पुरुषो दण्डः स नेता शासिता च सः। चतुर्णाम् आश्रमाणाञ्च धर्मस्य प्रतिभुः स्मृतः। दण्डः शास्ति प्रजः सर्वा दण्ड एवाभिरक्षति। दण्डः सुप्तेषु जागरति दण्डं धर्मं विदुर्बुधाः। समीक्ष्य स धृतः सम्यक् सर्वारञ्जयति प्रजाः। असमीक्ष्य प्रणीतस्तु विनाशयति सर्वतः। यदि न प्रणयेद्राजा दण्डं दण्डयेष्वतन्द्रितः। शूले मत्स्यानि वा पक्ष्यन् दुर्बलान् बलवत्तराः। अद्यात्काकः पुरोडाशं श्वाचौलिह्याद्वधिस्तथा। स्वाम्यं च न स्वात् कस्मिंश्चित् प्रवरते ताधरोत्तमम्।
सर्वो दण्डजितो लोको दुर्लभो हि शुचिर्नरः दण्डस्य हि भयात् सर्वं जगतोद्गयकल्पते देवदानवगन्धर्वा रक्षांसि पतगोरगाः तेऽपि भोगाय कल्पन्ते दण्डेनैव निपीडिताः दुष्येयुः सर्ववर्णाश्च विद्येरन् सर्वसेतवः सर्वलोकप्रकोपश्च भवेद्दण्डस्य विभ्रमात् यत्र श्यामो लोहिताक्षो दण्डश्चरति पापः प्रजास्तत्र न मुह्यन्ति नेता चेत् साधु पश्यति तस्याहुः सम्प्रणेतारं राजानं सत्यवादिनं समीक्ष्य कारिणं प्राज्यं धर्मकामार्थकोविदं तं राजा प्रणयं सम्यक् त्रिवर्गेणाभिवर्धते कामात्मा विषमः क्षुद्रो दण्डेनैव निहन्यते दण्डो हि सुमहत्तेजो दुर्धश्चाकृतात्मभिः धर्माद्विचलन्ति हन्ति नृपमेव स बान्धवं ततो दुर्गं च राष्ट्रं च लोकं च चराचरम् अन्तरिक्षगताश्चैव मुनीन् देवाश्च पीडयेत् स्वसहायेन मूढेन लुब्धेनाकृतबुद्धिना न शक्यो न्यायतो नेतुं सक्तेन विषयेषु च शुचिना सत्यसन्धेन यथा शास्त्रानुसारिणा प्रणेतुं शक्यते दण्डः सुसहायेन धीमता स्वराष्ट्रे न्यायवृत्तः स्यात् भृशदण्डश्च शत्रुषु सुहृत्स्वजिह्मः स्निग्धेषु ब्राह्मणेषु क्षमान्वितः एवं व्रतस्य नृपतेः शिलोच्छेनापि जीवितः विस्तीर्यते यशो लोके तैलबिन्दुरिवाम्भसि अतस्तु विपरीतस्य नृपतेरजितात्मनः संक्षिप्यते यशो लोके घृतबिन्दुरिवाम्भसि स्वे स्वे धर्मे निविष्टानां सर्वेषामनुपूर्वशः वर्णानाम् आश्रमाणां च राजा सृष्टोऽभिरक्षिता तेन यद्यत्सभृत्येन कर्तव्यं रक्षता प्रजाः तत्तद्गोऽहं प्रवक्ष्यामि यथा वदनुपूर्वशः ब्राह्मणान् पर्युपासीत प्रातरुत्थाय पार्थिवः त्रैविद्यवृद्धान् विदुषस्तिष्ठेत्तेषां च शासने वृद्धाश्च नित्यं सेवेत विप्रान् वेदविदः शुचीन् वृद्धसेवी हि सततं रक्षोभिरपि पूज्यते तेभ्योऽधिगच्छेद्विनयं विनीतात्मपि नित्यशः विनीतात्मा हि नृपतिर्न विनश्यति कर्हिचित् अवहो अविनिष्णाष्टा राजाना सपरिच्छदा वनस्था अपि राज्यानि विनयात् प्रतिपेदिरे वेनो विनिष्टो विनयान् नहुषश्चैव पार्थिवः सुदः पैजवनश्चैव सुमुखो निमिरेव च पृथुस्तु विनयाद्राज्यं प्राप्तवान् मनुरेव च कुबेरश्च धनैश्वर्यं ब्राह्मण्यं चैव गाधिजः त्रैविद्येभ्यस्त्रयीं विद्यां दण्डनीतिं च शाश्वतीम् आन्वीक्षिकीं च आत्मविद्यां वार्तारम्भाश्च लोकतः इन्द्रियाणां च ये योगं समातिष्ठि देवानिशं जितेन्द्रियो हि शक्नोति वशे स्थापयितुं प्रजाः दशकामसमुत्थानि तथाष्टौ क्रोधजानि च व्यसनानि दुरन्तानि प्रयत्नेन विवर्जयेत् कामजेषु प्रसक्तो हि व्यसनेषु महीपतिः वियुज्यतेऽर्थधर्माभ्यां क्रोधजे स्वात्मनैव तु मृगयाक्षो दिवा स्वप्नः परिवादस्त्रियो मदः तौर्यत्रिकं वृथाट्या च कामजो दशको गणः पैशून्यं साहसं द्रोहं
ईर्ष्यासूयार्थदूषणं वाग्दण्डजं च पारुष्यं क्रोधजोऽपि गणोष्टकः द्वयोरप्येतयोर्मूलं यं सर्वे कवयो विदुः तं यत्नेन जयेल्लोभं तज्जावेताबुभौ गुणौ पानमक्षास्त्रियश्चैव मृगया च यथाक्रमम् एतत् कष्टतमं विद्यात् चतुष्कं कामजे गणे दण्डस्य पातनं चैव वाक्पारुष्यार्थदूषणे क्रोधजेऽपि गणे विद्यात् कष्टम् एतत्त्रिकं सदा सप्तकस्यास्य वर्गस्य सर्वत्रैवानुषङ्गिणः पूर्वं गुरुतरं विद्याच्चयनमात्मवान् व्यसनस्य च मृत्योश्च व्यसनं कष्टमुच्यते व्यसनं योधौ व्रजति स्वर्यात्यवसनीमृतः मोलाच्छास्त्रविदः शूरान् लब्धाक्षान्नकुलोद्गतान् शचिवान् सप्तचाष्टौ वा प्रकुर्वीत परीक्षिताम् अपि यत् सुकरं कर्म तदप्येकेन दुष्करं विशेषतो सहायेन किन्तु राज्यं महोदयं तहि सार्धं चिन्तये नित्यं सामान्यं सन्धिविग्रहं स्थानं समुदयं गुप्तिं लब्धप्रशमनानि च तेषां संशयमभिप्रायम् उपलभ्य पृथक् पृथक् समस्तानां च कार्येषु विदध्याधितमात्मनः सर्वेषां तु विशिष्टेन ब्राह्मणेन विपश्चिता मन्त्रयेत् परमं मन्त्रं राजा षड्गुण्यसंयुतं नित्यं तस्मिन् समाश्वस्तः सर्वकार्याणि निक्षिपेत् तेन सार्धं विनिश्चित्य ततः कर्मशमारभेत् अन्यान् अपि प्रकुर्वीत शुचीन् प्राज्ञान् अवस्थितान् सम्यग् अर्थसमाहर्त्रीन् अमात्यान् सुपरीक्षितान् निर्वर्तेतास्य यावद्भिरिति कर्तव्यता नृभिः तावतो तन्द्रियान् दक्षान् प्रकुर्वीत विचक्षणान् तेषामर्थे नियुञ्जीत शूरान् दक्षान् कुलोद्गतान् शुचीनाकरकर्मान्ते भीरून्नन्तरनिवेशने दूतं चैव प्रकुर्वीत सर्वशास्त्रविशारदम् इङ्गिताकारचेष्टज्यं शुचिं दक्षं कुलोद्गतम् अनुरक्तः शुचिर्दक्षः स्मृतिमान् देशकालवित् पुष्मान्वीतभिर्वाग्मी दूतो राज्यः प्रशस्यते अमात्ये दण्ड आयत्तो दण्डे वैनयिकी क्रिया नृपतौ कोशराष्ट्रे च दूते सन्धिविपर्ययौ दूत एव हि सन्धत्ते भिन्नत्येव च संहतान् दूतस्तत्कुरुते कर्म भिद्यन्ते येन मानवाः न विद्यात्तस्य कृत्येषु निगूढेङ्गितचेष्टतैः आकारम् इङ्गितं चेष्टा भृत्येषु च चिकीर्षितं बुद्ध्वा च सर्वं तत्त्वेन परराजचिकीर्षितं तथा प्रयत्नमातिष्ठेत् यथात्मानं न पीडयेत् जाङ्गलं सस्यसम्पन्नम् आर्यप्रायमनाविलं रम्यमानन्तसामन्तं स्वजीव्यं देशमावशेत् धनवदुर्गं महीदुर्गम् अब्दुर्गं वाक्षमेव वा नृदुर्गं गिरिदुर्गं वा समाश्रित्य वसेत् पुरं सर्वेण तु प्रयत्नेन गिरिदुर्गं समाश्रयेत् येषां हि बाहुगुण्येन गिरिदुर्गं विशिष्यते तीर्णाद्यान्याश्रितास्त्वेषां मृगगरतास्त्रयाप्सराः त्रीण्युत्तराणि क्रमशः प्लवङ्गमनरामराः यथा दुर्गाश्रितान् एतौ नुपहिंसन्ति शत्रवः तथा रयो न हिंसन्ति नृपं दुर्गसमाश्रितम् एकः शतं योधयति प्राकारस्थो धनुर्धरः शतं दशसहस्राणि तस्माद्दुर्गं विधीयते तत्स्यादायुधसम्पन्नं धनधान्येन वाहनैः
ब्रह्मणे शिल्पिभिर्यन्त्रैर्वसेनोदकेन च तस्य मध्ये सुपर्याप्तं कारयेद्गृहमात्मनः गुप्तं सरवर्तुकं शुभ्रं जलवृक्षसमन्वितं तदस्याद्स्यद्वयोद्भार्यां सवर्णां लक्षणान्वितां कुले महति सम्भूयां हृद्यां रूपगुणान्वितां पुरोहितं च कुर्वीत वृणुयादेव चार्त्विजः तस्य गृह्याणि कर्माणि कुर्युर्वैतानि कानि च यजेत राजा क्रतुभिर्विविधैराप्तदक्षिणैः धर्मार्थ चैव विप्रेभ्यो दद्याद्भोगान् धनानि च सांवत्सरिकमाप्तैश्च राष्ट्राद्दाहरयेद्वलिं स्याच्चाम्नाय परो लोके वरते त पितृवन्नृषु अध्यक्षान् विविधान् कुर्यात् तत्र तत्र विवस्थितः तेस्य सर्वाण्यवेक्षेरन् नृणां कार्याणि कुर्वताम् आवृत्तानां गुरुकुलाद् विप्राणां पूजको भवेत् नृपाणां मक्षयो हेष निधिर्ब्राह्मो विधीयते न तस्तेनां न चामित्रा हरन्ति न च नश्यति तस्माद्राज्यानि धातव्यो ब्राह्मणेक्षक्षयो निधि न स्कन्दते न व्यथ्यते न विनश्यति कर्हिचित् वरिष्ठमग्निहोत्रेभ्यो ब्राह्मणस्य मुखे हुतं सममब्राह्मणे दानं द्विगुणं ब्राह्मणब्रुवे प्राधीते शतसाहस्रम् अनन्तं वेदपारगे पात्रस्य हि विशेषेण श्रद्दधानतयैव च अल्पं वा बहु वा प्रेत्य दानस्य फलमश्नुते समोत्तमाधमै राजा बाहूतः पालयन् प्रजाः न निवर्तैत संग्रामात् क्षात्रं धर्ममनुस्मरन् संग्रामेष्वनिवर्तित्वं प्रजानां चैव पालनं शुश्रूषां ब्राह्मणानां च राज्यां श्रेयस्करं परम् आहवेषु मिथोऽन्योन्यं जिघासन्तो महीक्षितः युध्यमानः परं शक्त्या स्वर्गं यान्त्यपराङ्मुखाः न कूटैरायुधैर्हन्याद् युध्यमानो रणे रिपून् न कर्णिभिर्नापि दिग्धैर्नाग्निरैज्ज्वलिततेजनैः न च हन्यात्स्थलारूढं न क्लीबं न कृताञ्जलिं न मुक्तकेशं नासीनं न तवास्मीति वादिनं न शुप्नं न विसन्नाहं न नग्नं न निरायुधं नायुध्यमानं पश्यन्तं न परेण समागतं नायुधव्यसनप्राप्तं नार्तं नातिपरीक्षितं न भीतं न परावृत्तं सतां धर्ममनुस्मरन् यस्तु भीतः परावृत्तः संग्रामे हन्यते परैः भर्तुर्यद्दुष्कृतं किञ्चित् तत्सर्वं प्रतिपद्यते यच्चास्य सुकृतं किञ्चित् मुत्रार्थमुपार्जितं भर्ता तत्सर्वमादत्ते परावृत्तहतस्य तु रथाश्चं हस्तिनं छन्नं धनं धान्यं पशुस्त्रियः सर्वद्रव्याणि कुप्यञ्च यो यज्जयति तस्य तत् राज्यश्च दुद्युरुद्धारम् इत्येषा वैदिकी श्रुतिः राज्या च सर्वयोधेभ्यो दातव्यं पृथग्विजितम् एषोऽनुपस्कृतः प्रोक्तो योधधर्मः सनातनः अस्माद्धर्मान्नच्यवेत क्षत्रियो घ्ननरिपून् अलब्धं चैव लिप्सेत लब्धं रक्षेत् प्रयत्नतः रक्षितं वर्धयेच्चैव वृद्धं पात्रेषु निक्षिपेत् एतत् चतुर्विधं विद्यात् पुरुषार्थप्रयोजनम् अस्य नित्यमनुष्ठानं सम्यक् कुर्यादतन्द्रितः अलब्धं मिच्छेद्दण्डेन लब्धं रक्षेदशेवक्षया रक्षितं वर्धयेद्वृद्ध्या वृद्धं पात्रेषु निक्षिपेत् नित्यमुद्यतदण्डः स्यान् नित्यं बिभ्रतपौरुषः
नित्यं संवृतसंवार्यो नित्यं छद्रानुसार्यरेः नित्यमुद्यतदण्डस्य कृष्णमुद्विजते जगत् तस्मात् सर्वाणि भूतानि दण्डेनैव प्रसाधयेत् अमाययैव वर्तेत न कथञ्चन मायया बुद्धेतारिप्रयुक्तां च मायां नित्यं ससंवृतः नास्य छिद्रं परो विद्याच्छिद्रं परस्य तु गुहेत् कूर्म इवाङ्गानि रक्षेद्विवरमात्मनः बकवच्चिन्तयेद्दर्थान् सिंहवच्च पराक्रमेत् वृकवच्चावलुम्पेत शशवच्च विनिष्पतेत् एवं विजयमानस्य यस्य स्युः परिपन्थिनः तानानाद्यैवंशं सर्वान् क्षामादिभिरुपक्रमैः यदि तेनुय तिष्ठेयुरुपाय हि प्रथमैस्त्रिभिः दण्डैर्नैव प्रशय्येताश्चनकैर्वशमानयेत् सामादीनामुपायानां चतुर्णामपि पण्डिताः सामदण्डौ प्रशंसन्ति नित्यं राष्ट्राभिवृद्धये यथोद्धरति निर्दाता कक्षं धान्यं च रक्षति तथा रक्षेन्नृपो राष्ट्रं हन्याच्च परिपन्थिनः मोहाद्राजा स्वराष्ट्रं यः कर्षयत्यनवेक्षया शोचिराद्भ्रश्यते राज्यात् जीविताच्च स बान्धवः शरीरकर्षणात् प्राणाः क्षीयन्ते प्राणिनां यथा तथा राज्यामपि प्राणाः क्षीयन्ते राष्ट्रकर्षणात् राष्ट्रस्य संग्रहे नित्यं विधानमिदमाचरेत् सुसंगृहीत्र राष्ट्रो हि पार्थिवः सुखमेधते द्वयोस्त्रयाणां पञ्चानां मध्ये गोलमधिष्ठितं तथा ग्रामशतानां च कुर्याद्राष्ट्रस्य संग्रहं ग्रामस्याधिपतिं कुर्याद् दशग्रामाधिपतिं तथा विंशतिंशयत्शतेशं च सहस्रपतिमेव च ग्रामदोषान् समुत्पन्नान् ग्रामिकः शनकः स्वयं संशयेद्ग्रामदेशाय दशेशो विंशतिशिने विंशतिशस्तु सत्सर्वं शतेशाय निवेदयेत् संशेद्ग्रामशतेशस्तु सहस्रपतये स्वयं यानि राजप्रदेयानि प्रत्यहं ग्रामवासिभिः अन्नपानेन्धनादीनि ग्रासिकस्तान्यन्वाप्नुयात् दशीकुलं तु भुञ्जीत विंशी पञ्चकुलानि च ग्रामं ग्रामशताध्यक्षः सहस्राधिपतिः पुरं तेषां ग्राम्याणि कार्याणि पृथक् कार्याणि चैव हि राज्योऽन्यः सचिवः सिद्धस्तानि पश्येत तन्द्रितः नगरे नगरे चैकं कुर्यात् सर्वार्थचिन्तकम् उच्चैस्थानं घोररूपं नक्षत्राणामिव गृहं सतानुपरिक्रमात्मेतत् सर्वान् एव सदा स्वयं तेषां वृत्तं परिणयेत् सम्यग्राष्ट्रेषु तच्चरैः राज्यो हि रक्षाधिकृताः परस्वादायिनः शठाः भृत्या भवन्ति प्रायेण तेभ्यो रक्षेदिमः प्रजाः ये कार्यकेभ्योऽर्थमेव गृहिणीयुः प्रापचेतसः तेषां सर्वस्वमादाय राजा कुर्यात् प्रावासनं राजा कर्मसु युक्तानां स्त्रीणां वेश्यजनस्य च प्रत्ययं कल्पयेद्वृत्तिं स्थानं कर्मानुरूपतः पणो देयोपकृष्टस्य षदुष्कृष्टस्य वेतनं षाड्मासिकस्तथाच्छादो धान्यद्रोणस्तु मासिकः क्रयविक्रयमध्वानं भक्तं च सपरिव्ययं योगक्षेमं च सम्प्रेक्ष्य वणिजो जापयेत्करान् यथा फलेन युज्येत राजा कर्ता च कर्मणां तथा वेक्ष्य नृपो राष्ट्रे
कल्पयेत् सततं करान् यथाल्पाल्पमदन्त्याद्यं वार्योकोवत्सत्सट्पदाः तथाल्पालो गृहीतव्यो राष्ट्राद्राज्याब्दिकः करः पश्चात्सभागं आदेयो राज्या पशुहिरण्ययोः धान्यानामष्टमो भागः षष्ठो द्वादश एव वा आददीताथ षड्भागं द्रमांसमधुसर्पिषां गन्धौषधिरसानां च पुष्पमूलफलस्य च पत्रशाकतृणानां च चर्मणां वैदलस्य च मृण्मयानां च भाण्डानां सर्वस्याश्वमयस्य च न्रियमाणोऽप्यदादीत न राजा स्वत्रियात्करं न च क्षुधास्य संसीयेत् क्षेत्रीयो विषये वसन् यस्य राज्यस्तु विषये क्षोत्रियः सीदति क्षुधा तस्यापि तत्क्षुधा राष्ट्रम् अचिरेणैव सीदति श्रुतवृत्ते विदित्वास्य वृत्तिं धर्म्यां प्रकल्पयेत् संरक्षेत् सर्वतश्चैनं पिता पुत्रमिवौरसं संरक्ष्यमाणो राज्यां यं कुरुते धर्ममन्वहं तेनायुर्वर्धते राज्यो द्रविडं राष्ट्रमेव च यत्किञ्चिदपि वर्षस्य दापयेत् करसञ्चितं व्यवहारेण जीवन्तं राजा राष्ट्रे पृथग्जनं कारुकाच्छिल्पिनश्चैव शूद्राश्चात्मोपजीविनः एकैकं कारयेत् कर्म मासि मासि महीपतिः नोच्छिद्यात्तात्मनो मूलं परेषां चातितिष्णया उच्छिद्यन्याह्यमात्मनो मूलम् आत्मानं ताश्च पीडयेत् तीक्ष्णश्चैव मृदुश्च स्यात् कार्यं वीक्ष्य महीपतिः तीक्ष्णश्चैव मृदुश्चैव राजा भवति सम्मतः आमत्यमुख्यं धर्मज्यं राज्यं दान्तं कुलोद्गतं स्थापयेत् आसने तस्मिन् अखिन्नः कार्ये क्षणेन्द्रणाम् एवं सर्वं विधायेदम् इति कर्तव्यमात्मनः युक्तश्चैवाप्रमत्तश्च परिरक्षेदिमः प्रजाः विक्रोशन्त्यो यस्य राष्ट्राद् ध्रियन्ते दस्युभिः प्रजाः सम्पश्यतः स भृत्यस्य मृत्यः स नु तु जीवति क्षत्रियस्य परो धर्मः प्रजानामेव पालनं निर्दिष्टफलभोक्ता हि राजा धर्मेण युज्यते उत्थाय पश्चिमे यामे कृतशौचः समाहितः हुताग्निब्रह्मणाश्चर्य प्रविशेत्स शुभां सभां तत्र स्थितः प्रजाः सर्वा प्रतिनद्य विसर्जयेत् विसृज्य च प्रजाः सर्वा मन्त्रयेत् सह मन्त्रिभिः गिरिपृष्ठं समारुह्य प्रासादं बारहो गतः अरण्ये निःशलोके वा मन्त्रयेदविभागतः यस्य मन्त्रं न जानन्ति समागम्य पृथग्जनाः सकृत्स्नां पृथिवीं भुङ्क्ते कोशहीनोऽपि पार्थिवः जडमूकान्धबधिरास्तैर्यज्ञोनान्वयोतिगान् स्त्रीमलेच्छवितव्यङ्गान् मन्त्रकाले पशारयेत् भिन्दन्त्वमवता मन्त्रं तैर्यज्ञोनास्तथैव च स्त्रियाश्चैव विशेषेण तस्मात् मात्रादृतो भवेत् मध्यन्दिनेऽर्धरात्रे वा विश्रान्तो विगतक्लमः चिन्तयेद्धर्मकामार्थान् सार्धं तैरेक एव वा परस्परविरुद्धानां तेषां च समुपार्जनं कन्यानां सम्प्रदानं च कुमाराणां च रक्षणं दूतसम्प्रेषणं चैव कार्यशेषं तथैव च अन्तःपुरप्रचारं च रणिधीनां च चेष्टितं कृष्णं चाष्टविधं कर्म पञ्चवर्गं च तत्त्वतः अनुरागपरागौ च प्रचारं मण्डलस्य च
मध्यमस्य प्रचारं च विजिगीषोश्च चेष्टितम् उदासीनप्रचारं च शत्रोश्चैव प्रयत्नतः एतः प्रकृतयो मूलं मण्डलस्य समासतः अष्टौ चान्यः समाख्याता द्वादशैव तुतः स्मृताः अमात्यराष्ट्रदुर्गार्थ दण्डाख्यः पञ्चचापराः प्रत्येकं कथिता ह्येताः संक्षेपेण द्विसप्ततिः अनन्तरमरिं विद्यात् अरिसेविनमेव च अरेरनन्तरं मित्रम् उदासीनं तयोः परम् तान् सर्वान् अभिसन्दध्यात् सामादिभिरुपक्रमैः व्यस्तैश्चैव समस्तैश्च पौरुषेण नयेन च सन्धिं च विग्रहं चैव यानवासनमेव च वेधीभावं संश्रयं च षड्गुणाश्चिन्तयेत् सदा आसनं चैव यानं च सन्धिं विग्रहमेव च कार्यं वीक्ष्य विवृञ्जीत द्वैधं संश्रयमेव च सन्धिं तु द्विविधं विद्यात् राजा विग्रहमेव च उभे यानासने चैव द्विविधः संश्रयः स्मृतः समानयानकर्मा च विपरीतस्तथैव च तदा त्वा यदि संयुक्तः सन्धिर्जेयो द्विलक्षणः स्वयं कृतश्च कार्यार्थम् अकाले काल एव वा मित्रस्य चैवापकृते द्विविधो विग्रहः स्मृतः एकाकिनश्चात्यैके कार्ये प्राप्ते यदृच्छया संहतस्य च मित्रेण द्विविधं यानमुच्यते क्षीणस्य चैव क्रमशो देवात् पूर्वकृतेन वा मित्रस्य चानुरोधेन द्विविधं स्मृतमासनम् बलस्य स्वामिनश्चैव स्थितिः कार्यार्थसिद्धये द्विविधं कीर्त्यते द्वैधं षड्गुण्यगुणवेदिभिः अर्थसम्पादनार्थं च पीड्यमानस्य शत्रुभिः साधुषु व्यपदेशार्थं द्विविधः संशयः स्मृतः यदावगच्छेदायत्तम् आधिक्यं ध्रुवमात्मनः तदा त्वेचल्पिकां पीडां तदा सन्धिं समाश्रयेत् यदा प्रशिष्टा मन्येत सर्वास्तु प्रकृतिर्भृशम् अत्युच्छ्रितं तथात्मानं तदा कुर्वेत विग्रहम् यदा मन्येत भावेन हृष्टं पुष्टं बलं स्वकं परस्य विपरीतं च तदा यायाद्रिपुं प्रति यदा तुषात् परीक्षीणो वाहनेन बलेन च तदा शीतप्रयत्नेन शनकैः सान्त्वयन्नरीन् मन्येतारिं यदा राजा सर्वथा बलवत्तरं तदा द्विधा बलं गत्वा साधयेत् कार्यमात्मनः यदा परबलानां तु गमनीयतमो भवेत् तदा तु संश्रयेत् क्षिप्रं धार्मिकं बलिनं नृपं निग्रहं प्रकृतीनां च कुर्याद्योरिबलस्य च उपसेवेत तं नित्यं सर्वयन्त्रैर्गुरुं यथा यदि तत्रापि सम्पश्येद् दोषं संश्रयकारितं सुयुध्यतमेव तत्रापि निर्विशङ्कः समाचरेत् सर्वोपायैस्तथा कुर्यान् नीतिज्ञः पृथिवीपतिः यथा सभ्याभ्यधिका नर्ष्युर्मित्रोदासीनशत्रवः आयतिं सर्वकार्याणां तदा त्वं च विचारयेत् आतीतानां च सर्वेषां गुणदोषौ च तत्त्वतः आयत्यां गुणदोषज्ञस्तदा त्वे क्षिप्रनिश्चयः अतीते कार्यशेषज्ञः शत्रुभिर्नाभिभूयते यथैनं नाभिसन्दध्युर्मित्रोदासीनशत्रवः तथा सर्वं समिदध्यात् एष सामासिको नयः यदा तु यानमातिष्ठेद् अरिराष्टं प्रति प्रभुः तदानेन विधानेन यादाद् अरिपुरं शनैः मार्गशीर्षे शुभे मासि यायाद्यात्रां महीपतिः
फाल्गुनं वाथ चैत्रं वा मासौ प्रति यथा बलम् अन्येष्वपि तु कालेषु यदा पश्येद्भुवं जयं तदा यायाद्विगृह्यैव व्यसने चोत्थिते रिपोः कृत्वा विधानं मूले तु यात्रिकं च यथाविधि उपगृह्यास्पदं चैव चारान् सम्यग् विधाय च हंसोऽद्य त्रिविधं मार्गं षड्विधं च बलं स्वकं साम्प्रदायिककल्पेन यायादरिपुरं शनैः शत्रुसेविनि मित्रे च गूढे युक्ततरो भवेत् गतप्रत्यागते चैव स हि कष्टतरो रिपुः दण्डव्यूहेन तन्मार्गं यायात्तु सकटेन वा वराहमकराभ्यां वा शुच्या वा गरुडेन वा यतश्च भयमाशङ्केत् ततो विस्तारयेद्बलं पद्मेन चैव व्यूहेन निविशेत सदा स्वयं सेनापतिबलाध्यक्षौ सर्वदिक्षु निवेशयेत् यत्तश्च भयमाशङ्केत् प्राचीं तां कल्पयेद्विषं गुलमाश्च स्थापयेदाप्तान् कृतसंज्ञानसम्मत्ततः स्थाने युद्धे च कुशलान् अभिरूनविकारिणः संहतान्योधयेत् कल्पान् कामं विस्तारयेद्बहून् शुच्या वज्रेण चैवेतान् व्यूहेन व्यूह्य योधयेत् स्यन्दनाश्चे समये युद्धेद् एदनूपेनोद्विपैस्तथा वृक्षगुल्माव्रते चापैरचिर्मायुधैस्थले कुरुक्षेत्राश्च मत्स्यांश्च पञ्चालाशूरसेन्जान् दीर्घान् लुंहंश्चैव नगरान् ग्रानीकेषु योजयेत् प्रहर्षयेद्बलव्यूहं ताश्च सम्यक् परीक्षयेत् चेष्टाश्चैव विजानीयाद् अरिन्योधयतामपि उपरुध्यारिमासीत राष्ट्रं चास्योपपीडयेत् दूषयेच्चास्य सततं यवसान्नोदनेन्धकं भिञ्जाच्चैव तडागानि प्राकारपरिखास्तथा समस्कन्दयेच्चैनं रात्रौ वित्रासयेत्तथा उपजप्यान्नुपजपेत् युद्धेतैव च तत्कृतं युक्ते च दैवे युद्धेत जयप्रेसुरप्रेतभिः साम्ना दानेन भेदेन समस्तैरथवा पृथक् विजेतुं प्रयते तारीन् न युद्धेन कदाचन अनित्यो विजयो यस्माद् दृश्यते युध्यमानयोः पराजयश्च संग्रामे तस्माद्युद्धं विवर्जयेत् त्यायाणामप्युपायानां पूर्वोक्तानां संभवे तथा युद्धेत सम्पन्नो विजयेत रिपून्यथा जित्वा सम्पूजयेद्दैवान् ब्राह्मणाश्चैव धार्मिकान् प्रदद्यात् परिहाराश्च ख्यापयेदभयानि च सर्वेषां तु विदित्वैषां समासेन चिकीर्षितं स्थापयेत् तत्र तद्वंश्यं कुर्याच्च समयक्रियां प्रमाणानि च कुर्वीत तेषां धर्मान्यथोदितान् रत्नैश्च पूजयेदैनं प्रधानपुरुषैः सह आदानमप्रियकरं दानं च प्रियकारकम् अभीप्सितानामरथानां काले युक्तं प्रशस्यते सर्वं क्रमेदमायत्तं विधाने दैवमानुषे तयोर्दैवमचिन्त्यं तु मानुषे विद्यते क्रिया सह वापि व्रजेत्युक्तः सन्धिं कृत्वा प्रयत्नतः मित्रं हिरण्यं भूमिं वा सम्पक्ष्यंस्त्रं त्रिविधं फलं पार्ष्णिग्राहं च सम्प्रेक्ष्य तथा क्रन्दं च मण्डले मित्रादथाप्यमित्राद्वा यात्राफलमवाप्नुयात् हिरण्यभूमिसम्प्राप्य पार्थिवो न तथैधते यथा मित्रं ध्रुवं लब्ध्वा कृशमप्याययत्
परीक्षितम्। धर्मज्ञं च कृतज्ञं च तुष्टप्रकृतिमेव च अनुरक्तं स्थिरारम्भं लघुमित्रं प्रशस्यते प्राज्ञं कुलीनं शूरं च दक्षं दातारमेव च कृतज्ञं धृतिमन्तं च कष्टमाहुररिम्बुधा आर्यता पुरुषज्ञानं शौर्यं करुणवेदिता स्थौललक्ष्यं च सततम् उदासीनगुणोदयः क्षेम्यां सस्यप्रदां नित्यं पशुवृद्धिकरीमपि परित्यजेन्द्रपो भूमिम् आत्मार्थम् अविचारयन् आपदरथं धनं रक्षेत् दारान् रक्षेत् धनैरपि आत्मानं सततं रक्षेत् दारैरपि धनैरपि सह सर्वः समुत्पन्नः प्रशमीक्ष्यापदो भृशं संयुक्तांश्च वियुक्तांश्च सर्वोपयान् सृजेद्बुधः उपेतारमुपेयं च सर्वोपायात् सकृत्स्नशः एतत्त्रयं समाश्रित्य प्रयेतार्थसिद्धये एवं सर्वमिदं राजा हर्षं मन्त्रमन्त्रिभिः व्यायाम्याप्लुत्य मध्याह्ने भोक्तुमन्तः पुरं विशेत् तत्रात्मभूतैः कालज्ञैर्हार्यै परिचारकैः सुपरीक्षितमन्नाद्यम् अद्यान्मन्त्रैर्विशापहैः विषघ्नैरगदैश्चास्य सर्वद्रव्याणि योजयेत् विषघ्नानि च रत्नानि नियतो धारयेत् सदा परीक्षिता स्त्रियश्चैनं व्यजनोदकधूपनैः वेषाभरणसंशुद्ध्याः स्पृशेयुः सुसमाहिताः एवं प्रयत्नं कुर्वीत यानशय्यासनाशने स्नाने प्रसाधने चैव सर्वालङ्कारकेषु च भुक्त्वा चिरन् हरेच्चैव स्त्रीभिरन्तःपुरे सह विहृत्य तु यथा कालं पुनः कार्याणि चिन्तयेत् अलङ्कृतश्च सम्पश्येद् आयुधीयं पुनर्जनं वाहनानि च शर्वाणि शस्त्राण्याभरणानि च सन्ध्यां चोपास्य संशृणुयाद् अन्तरवेश्मनि शस्त्रभृत् रहस्याख्यायिनां चैव प्रणिधीनां च चेष्टितं गत्वा कक्षान्तरं त्वैन्यं समनुज्याप्यतं जनं प्रविशेद्भोजनार्थं च स्त्रीवृत्तोऽन्तः पुरं पुनः तत्र भुक्त्वा पुनः किञ्चित् तूर्यघोषैः प्रहर्षितः संविशेत्तु यथा कालम् उत्तिष्ठेच्च गतक्लमः एतद्विधानमातिष्ठेद् अरोगः पृथिवीपतिः अस्वस्थः शर्वमेतत्तु भृत्येषु विनियोजयेत् इति मानवधर्मशास्त्रे भृगुप्रोक्तायां संहितायां सप्तमोऽध्यायः। ओम्।